ॐ श्री गणेशाय नमः। अथ श्री पद्मपुराणोक्त निरोगकारी आदित्य हृदय स्तोत्र। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, हरितहयरथं दिवाकरं घृणिरिति बीजं, नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः, अंशुमानिति कीलकम्, अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य, ललाटे तु रविं न्यसेत्, विन्यसेत् करयोः सूर्यं, कर्णयोश्च दिवाकरं, नासिकायां न्यसेत् भानुं, मुखे वै भास्करं न्यसेत्, पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्, सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं, बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्, वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे, हस्ताउष्णुकरः पातु हृदयं पातु भानुमान्, स्तनभारं महातेजा आदित्यमुदरे न्यसेत्, पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले, कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत्, जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः, पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं, सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्, बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः पर्जन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कण्ठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहोः पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षिणहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकाय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभौ विद्यात् आदित्याय नमः। कट्यां हंसाय नमः। ऊर्वो रुद्राय नमः। जान्वो गोपतये नमः। जङ्घयोः सवित्रे नमः। पादयोः विवस्वते नमः। गुल्फयोः प्रभाकराय नमः। सर्वांगे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघनंसाय नमः। अभ्यन्तरे भगाय नमः। ध्यानम् भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्यस्तुतिः। अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः। सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णुकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षिणहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकाय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यात् आदित्याय नमः कट्यां हंसाय नमः ऊर्वो रुद्राय नमः जाह्नवो गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः। ध्यानम्। भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्य स्तुतिः। अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः, अंशुमानिति कीलकम्, अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णुकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षिणहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकाय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यात् आदित्याय नमः कट्यां हंसाय नमः ऊर्वो रुद्राय नमः जाह्नवो गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः। ध्यानं भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्य स्तुतिः। अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने। जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः, अंशुमानिति कीलकम्, अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्, विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं, नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्, पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्, सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं, बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्, वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे, हस्ताउष्णुकरः पातु हृदयं पातु भानुमान्, स्तनभारं महातेजा आदित्यमुदरे न्यसेत्, पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले, कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत्, जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः, पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः पर्जन्याय नमः, जिह्वायां तीक्ष्णाय नमः, कण्ठे सुवर्णरेतसे नमः, स्कन्धयोः तिग्मतेजसे नमः, बाहोः पूषणाय नमः, पृष्ठे मित्राय नमः, दक्षिणहस्ते वरुणाय नमः, वामहस्ते त्वष्टारं नमः, हस्तौ उष्णकाय नमः, हृदये भानुमते नमः, स्तनयोः महातेजसे नमः, उदरे आदित्याय नमः, पृष्ठे अर्घमणाय नमः, नाभौ विद्यात् आदित्याय नमः, कट्यां हंसाय नमः, ऊर्वो रुद्राय नमः, जान्वो गोपतये नमः, जङ्घयोः सवित्रे नमः, पादयोः विवस्वते नमः, गुल्फयोः प्रभाकराय नमः, सर्वाङ्गे सहस्रांशवे नमः, दिग्विदिक्षु भगाय नमः, बाह्ये तमोघनंसाय नमः, अभ्यन्तरे भगाय नमः। ध्यानं भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्य स्तुतिः। अग्निमीले नमस्तुभ्यं ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः। नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं। सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः। सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता। हरितहयरथं दिवाकरं घृणिरिति बीजं। नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः। अंशुमानिति कीलकम्। अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं। नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं। बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे। हस्तावुष्णुकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले। कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः। पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः। ललाटे रवये नमः। करयोः सूर्याय नमः। कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः पर्जन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कण्ठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहोः पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षिणहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकाय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभौ विद्यात् आदित्याय नमः। कट्यां हंसाय नमः। ऊर्वो रुद्राय नमः। जान्वो गोपतये नमः। जङ्घयोः सवित्रे नमः। पादयोः विवस्वते नमः। गुल्फयोः प्रभाकराय नमः। सर्वांगे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघनंसाय नमः। अभ्यन्तरे भगाय नमः। ध्यानम् भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्य स्तुतिः। अग्निमीले नमस्तुभ्यं ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ताउष्णुकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षिणहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकाय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यात् आदित्याय नमः कट्यां हंसाय नमः ऊर्वो रुद्राय नमः जाह्नवो गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः। ध्यानम् भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम्। ॐ घृणिः सूर्य आदित्य। सूर्यस्तुतिः। अग्निमीले नमस्तुभ्यं ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः, अंशुमानिति कीलकम्, अग्निकर्म इति मन्त्रः। मम सर्वरोग निवारणाय श्रीसूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्, विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं, नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्, पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्, सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं, बाह्वोस्तु पूषणं चैव। मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे। हस्तावुष्णुकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले। कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः। पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः। ललाटे रवये नमः। करयोः सूर्याय नमः। कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः पर्जन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कण्ठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहोः पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षिणहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकाय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभौ विद्यात् आदित्याय नमः। कट्यां हंसाय नमः। ऊर्वो रुद्राय नमः। जान्वो गोपतये नमः। जङ्घयोः सवित्रे नमः। पादयोः विवस्वते नमः। गुल्फयोः प्रभाकराय नमः। सर्वाङ्गे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघनंसाय नमः। अभ्यन्तरे भगाय नमः। ध्यानम् भास्वद्रत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रो। सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते। अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य। सूर्यस्तुतिः। अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे। अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां। विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः। सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने। जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे। नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं। तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां। सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यार्पणमस्तु।